नमो अरिहन्तानां नमो सिद्धानां नमो आयर्यानां नमो उवजायानां नमो लोये सवसाहुनम् एसो पञ्चनमुकारो सवपावपनासनो मङ्गलाणं च सवेसीं पाढमं हवै मङ्गलम् नमो अरिहन्तानां नमो सिद्धानां नमो आयर्यानां नमो उवजायानां नमो लोये सवसाहुनम् एसो पञ्चनमुकारो सवपावपनासनो मङ्गलाणं च सवेसीं पाढमं हवै मङ्गलम् नमो अरिहन्तानां नमो सिद्धानां नमो आयर्यानां नमो उवजायानां नमो लोये सवसाहुनम् एसो पञ्चनमुकारो सवपावपनासनो मङ्गलाणं च सवेसीं पाढमं हवै मङ्गलम् नमो अरिहन्तानां नमो सिद्धानां नमो आयर्यानां नमो उवजायानां नमो लोये सवसाहुनम् एसो पञ्चनमुकारो सवपावपनासनो मङ्गलाणं च सवेसीं पाढमं हवै मङ्गलम् नमो अरिहन्तानां नमो सिद्धानां नमो आयर्यानां नमो उवजायानां नमो लोये सवसाहुनम् एसो पञ्चनमुकारो सवपावपनासनो मङ्गलाणं च सवेसीं पाढमं हवै मङ्गलम् नमो अरिहन्तानां नमो सिद्धानां नमो आयर्यानां नमो उवजायानां नमो लोये सवसाहुनम् एसो पञ्चनमुकारो सवपावपनासनो मङ्गलाणं च सवेसीं पाढमं हवै मङ्गलम् नमो अरिहन्तानां नमो सिद्धानां नमो आयर्यानां नमो उवजायानां नमो लोये सवसाहुनम् एसो पञ्चनमुकारो सवपावपनासनो मङ्गलाणं च सवेसीं पाढमं हवै मङ्गलम् नमो अरिहन्तानां नमो सिद्धानां नमो आयर्यानां नमो उवजायानां नमो लोये सवसाहुनम् एसो पञ्चनमुकारो सवपावपनासनो मङ्गलाणं च सवेसीं पाढमं हवै मङ्गलम् नमो अरिहन्तानां नमो सिद्धानां नमो आयर्यानां नमो उवजायानां नमो लोये सवसाहुनम् एसो पञ्चनमुकारो सवपावपनासनो मङ्गलाणं च सवेसीं पाढमं हवै मङ्गलम् नमो अरिहन्तानां नमो सिद्धानां नमो आयर्यानां नमो उवजायानां नमो लोये सवसाहुनम् एसो पञ्चनमुकारो सवपावपनासनो मङ्गलाणं च सवेसीं पाढमं हवै मङ्गलम् नमो अरिहन्तानां नमो सिद्धानां नमो आयर्यानां नमो
उवजायानं नमो लोये सवसाहुनम् एसो पञ्चनमुत्कारो सवपावपनाशनो मङ्गलाणं च सवेसीं परमं हवै मङ्गलम् नमो अरिहन्तानं नमो सीतानं नमो आयर्यानं नमो उवजायानं नमो लोये सवसाहुनम् एसो पञ्चनमुत्कारो सवपावपनाशनो मङ्गलाणं च सवेसीं परमं हवै मङ्गलम्।